वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगौलायां व्याकरण विभागे सहायकाचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते परमलघुमंजूषायां निपातार्थ निरूपणाख्ये पाठे नै प्रसज्य प्रतिषेधार्थः कः इति निरूप्यते। तदधिकृत्य पाठयिष्यामि। तत्र ये मुख्याः पाठ्यांशाः वर्तन्ते ते इत्थं सन्ति। तत्र प्रसज्य प्रतिषेधो नाम कः, समस्त असमस्त नयर्थः कः, नयर्थः विशेष्यः क्रियागुणौ प्रति इति निरूपणं, तत्र तार्किकमतखण्डनं, नयर्थबोध विषये तार्किकमतानुवादः तत्खण्डनम्, एवमेव घटो न पटः इत्यत्र शाब्दबोधेऽपि नैयायिकानां मतभेदः वर्तते, तस्मात् तन्मतखण्डनम् इत्येते विषयाः नाम एते मुख्याः अंशाः अत्र पाठे विचारयिष्यन्ते। एतान् अधिकृत्य पाठयामि, शृण्वन्तु। पूर्वस्मिन् पाठे भवद्भिः उपसर्गाणाम् अर्थद्योतकत्वं कथमिति पठितं। तत्र उपसर्गाणां द्योतकत्वादेव प्रतिष्ठते इत्यादौ तिष्ठतेरेव गतिवाचित्वं धातूनामनेकार्थत्वात् प्रशब्दस्तु तदर्थद्योतकः, धातूनामनेकार्थत्वं तु भाष्ये प्रमाणितम्। अतएव पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति सिद्धान्तश्च तत्र उक्तः। पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्युक्त्वा नैतत्सारम् इत्यादि भाष्येण तस्य निराकरणात् पूर्वं धातु साधनेन इत्येव परमसिद्धान्तः। अतएव प्रत्ययः नेरध्ययने इत्यादि निर्देशाः संगच्छन्ते इति भवद्भिः पठितं। ततः तस्मिन्नेव पाठे नाम पूर्वस्मिन् पाठे निपात विशेषाणाम् अर्थनिरूपणाय आदौ इव शब्दार्थनिरूपणम् आरब्धं। तत्र इव नाम चंद्र इव मुखम् इत्यत्र चंद्रपदस्य स्वसदृशे अप्रसिद्धारूपा लक्षणा सा च प्रतियोगिता निरूपक सादृश्यवती इव पदं तत्र तात्पर्यग्राहकं। नैयायिकास्तु शक्त्यैव सादृश्यार्थस्य उक्ते लक्षणा न स्वीकार्या इवार्थः सादृश्यं तत्र प्रतियोग्यनुयोगी भावेनैव चंद्रमुखयोः अन्वये सिद्धे इत्यादिकं वदन्ति। परन्तु चंद्र इव मुखं दृश्यते चंद्रमिव मुखं पश्यामि इत्यादौ तन्मते चंद्रपदस्य मुखरूप कर्मक सामानाधिकरण्याभावात् अभिहित अनभिहितात्व व्यवस्था प्रयुक्तत्व विभक्तिः न स्यात्, भेदेन अन्वये षष्ठी च स्यात् इति दोषश्च तत्र उक्तः। ततः ग्रंथकारेण स्वमते कः इवार्थः तद्धि इव शब्दस्य उपमानता द्योतकत्वम्, उपमानत्वं च उपमानोपमेय उभयनिष्ठ साधारण धर्मवत्वेन ईषदितर परिच्छेदकत्वं तद्धर्मवत्तया परिच्छेद्यत्वं च उपमेयत्वम् इत्यादिकं सर्वं निरूपितम्। तन्निरूप्य नयर्थः द्विविधः भवति, पर्युदासः प्रसज्य प्रतिषेधश्च इत्युक्त्वा आरोपित विषयत्वं नै पर्युदास द्योत्यम् इत्येतत् प्रतिपाद्य आरोप विषयत्वं च आरोपित विषय द्योतकत्वं च नयः स्वसमभिव्याहृत घटादिपदानाम् आरोपित प्रवृत्ति निमित्त बोधकत्वे तात्पर्य ग्राहकत्वं प्रवृत्ति निमित्तं घटत्व ब्राह्मणत्वादीनाम्। तस्मात् अब्राह्मण इत्यादौ आरोपित ब्राह्मणत्ववान् इत्यर्थः ज्ञायते। आरोपित ब्राह्मणत्ववान् कः इत्युक्ते क्षत्रियादिरित्येव सदृशे एव तत्र लक्षणायाः स्वीकाराद्वा तथा वक्तव्यम्। अतएव उत्तरपदार्थ प्राधान्यं नैतत्पुरुषस्य इत्यपि प्रवादः संगच्छते। ततः सादृश्यादयः अर्थाः नयर्थाः षड् भवन्ति। तत्र वाक्यपदीय कारिका उद्धृता तत्सादृश्यम् अभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च नयर्थः षट् प्रकीर्तिता इति। तत्र प्रायेण पर्युदासः स्वसमभिव्याहृत पदेन सह समस्तरूपेणैव भवति, क्वचित्तु समासस्यापि विकल्पदर्शनात् असमस्तेऽपि दृश्यते इत्यनया रीत्या नै पर्युदास विषयपर्यन्तं पूर्वस्मिन् पाठे भवद्भिः अधीतं। सम्प्रति नै प्रसज्य प्रतिषेधमधिकृत्य तत्र वैयाकरणमतं किं तार्किकमतं किं तार्किकमत दूषणम् अनन्तरं पाठान्ते एवार्थश्च कः इति अस्य प्रसंगः इत्यादिकम् अत्र अध्यापयिष्यते।
तत्र प्रसज्य प्रतिषेधो नाम कः इति अधुना आरभ्यते। नयः द्वितीयः भेदः भवति प्रसज्य प्रतिषेधः। अयं हि समस्तः असमस्तश्च इति द्विविधः। तत्र विशेष्यतया क्रियान्वय नियमात् सुबन्तेन असामर्थ्येपि असूर्यललाटयोः दृशितपोः इत्यादि ज्ञापकात् समासः। तदुक्तं प्रसज्य प्रतिषेधो हि क्रियया सह यत्र नहि इति कारिकायाम्। अत्र क्रियापदं गुणस्यापि उपलक्षणम् इति बहवः तथा व्याख्यान्ति। अतएव नयसूत्रे भाष्ये प्रसज्यायं क्रियागुणौ ततः पश्चात् निवृत्तिं कुरुतः इत्युक्तम्। उदाहरणं तु नास्माकमेकं प्रियमिति एकप्रिय प्रतिषेधे बहुप्रिय प्रतीतिः इति। एवं न संदेहः असंदेहः नोपलब्धिः इत्याद्युदाहरणं गुणस्य संदेहादीनां गुणत्वात्। क्रियोदाहरणञ्च अनचि च गेहे घटो नास्ति इत्यादि। अत्र यदुक्तं संक्षेपेण तस्य किञ्चित् स्फोरणं क्रियते। प्रसज्य प्रतिषेधे नै क्रियया सह अन्वेति विशेष्य रूपेण। सुबन्तेन सह तु एकार्थी भावाभावात् सामर्थ्यहीनतया समर्थ पदविधि नियमानुसारेण कथं समासः तत्र स्यात् इति चेत् सामान्यतया प्रसज्य प्रतिषेधे सुबन्तेन सह न समासावसरः, तथापि कतिपय प्रयोगे अपवाद रूपेण समास प्रयोगोपि दृश्यते। नेक्स्ट असूर्य ललाटयोः दृशितपोः इति सूत्रे तत्र उदाहरणं असूर्यं पश्याः राजदाराः इति। सूर्यमपि न पश्यन्ति इति तदर्थः। सूत्रमिदं असूर्यवाचक उपपदे दृशधातोः खशं विदधाति। अत्र नै संबन्धः दृशिक्रियया सह एव न तु सूर्यशब्देन। सूर्यं न पश्यन्ति इति विग्रहात्। एवञ्च क्रियायामेव नयः सम्बन्धः वर्तते, न तु सूर्येण इति नाम सुबन्तेन। अतः नै सूर्ययोः परस्पर अनन्वितरूप सामर्थ्याभावात् समासावसराभावेपि व्यवहारे तथा प्रयोगदर्शनात् पाणिनिना सूत्रं प्रणीतम्। अनेन सिद्ध्यति यत् क्वचित् सामर्थ्याभावेपि समासो भवति इति। अयं हि असमर्थ समासः इति कथ्यते। एतादृश रीत्या यत्र यत्र समासः विधीयते तत्र असमर्थ समासः इति वादः क्रियते अस्माभिः। अत्र क्रियापदं गुणस्योपलक्षणम् इति कथितं खलु, तस्य कः भावः इत्युक्ते नै सूत्रे भाष्ये नै समासे उत्तरपदार्थ प्राधान्ये सति इदं संगृहीतं भवति। किम् अनेकमिति किमत्र संगृहीतम् एकवचनं कथं पुनरेकस्य प्रतिषेधे बहूनां संप्रत्ययः स्यात् प्रसज्यायं क्रियागुणौ ततः पश्चात् निवृत्तिं करोति इति। तद्यथा आसय शायय भोजय अनेकम्। एतद् भाष्यम् अधिकृत्य कैयटेन किमुक्तं निराश्रययोश्च क्रियागुणयोः असंभवात् अनियत संख्य द्रव्याक्षेपे सति एक प्रतिषेधात् बहूनां प्रतीतिः इति। एतच्च प्रसज्य प्रतिषेधः उच्यते। ततः अग्रे पुनः भाष्ये यद्यपि तावत् अत्रैतत् शक्यते वक्तुं यत्र क्रियागुणौ प्रसज्येते यत्र तु खलु पुनर्न प्रसज्येते तत्र कथम् अनेकं तिष्ठति इत्यादि। तत्र पुनः कैयटः व्याख्याति यत्र तु पूर्वमेव प्रतिषेधः पश्चात् क्रियागुण विधानं तत्र कथं बहूनां संप्रत्ययः इति प्रश्नः। भाष्ये भवति च एवं जातीयकानामपि एकस्य प्रतिषेधेन बहूनां संप्रत्ययः तद्यथा नन एकं प्रियं नन एकं सुखम् इत्यादि। अनेन भाष्येण प्रसज्य प्रतिषेधस्य क्रियागुण विषयत्वम् उक्तं। नाम अयं प्रतिषेधः क्रियायां गुणे च अन्वेति इत्यर्थः। अत्र ग्रन्थकारेण नन एकं प्रियम् इति भाष्योक्त उदाहरणे द्वितीयं न इत्यस्य अस्माकम् इत्यर्थः भवति। तत् पूर्वमेव मूल्ये सूचितं न अस्माकम् एकं प्रियम् इत्यादि। तदेव विवरणतया तत्र उक्तं नास्माकमेकं प्रियम्। अत्र नयः सम्बन्धः एकत्वसंख्यया वर्तते न तु क्रियया। तेन एकप्रिय प्रतिषेधे एकाधिक प्रियावभासनं तत्र जायते। संख्यायाः गुणत्वात् गुणविषये उदाहरणमिदम्। अन्यान्युदाहरणानि न संदेहः नोपलब्धिः। न संदेहः इत्युक्ते असंदेहः इत्यादि। संदेहोपलब्धीनामपि गुणत्वात् तत्र गुणस्य उदाहरणानि भवन्ति।
क्रियोदाहरणं तु अनचिच इति सूत्रं। तत्र अचः परस्य यरो द्वे वास्तः न त्वचि इत्युक्तम् इति अर्थः तत्र कौमुद्यां वर्णितं खलु। तत्र अचिसति न इति तदर्थः। अचिसति न इत्युक्ते अत्र प्रसज्यप्रतिषेधः इति। यद्यत्र पर्युदासः स्यात् तर्हि लाघवात् पाणिनिः हलि इत्येव वदेत्, परन्तु पाणिनिना तु अनचि च इत्युक्तं न तु हलि च इति। एवमेव गेहे घटो नास्ति इत्यत्रापि नयः अस्ति क्रियायाम् अन्वयः गेह निरूपित विषयतावत् घटकर्तृका या सत्ता तत् प्रतियोगिताकः अभावः इति सत्तायाः अत्र प्रतिषेधः उच्यते। अनया रीत्या प्रसज्य प्रतिषेधस्य स्थूलरूपेण विवेचनं कृतं। तत्र प्रसज्य प्रतिषेधः समस्तः असमस्तश्च भवति इति उक्तम्। अतः क्रमेण समस्तासमस्तनयर्थः कः इति अधुना उच्यते। एतावता प्रसज्य प्रतिषेधरूपणे समस्तासमस्ततया वर्तते इति उदाहरणान्यपि उक्तानि। समस्तनयस्तु अत्यन्ताभावः अर्थः। तत्र प्रत्येकमर्थः वर्ण्यते। समस्तनयस्तु अत्यन्ताभावः एव अर्थः, असमस्तस्य तु अत्यन्ताभावः अन्योन्याभावश्च उभयम्। तत्र को नाम अत्यन्ताभावः इत्युक्ते तादात्म्येतर सम्बन्धाभावः अत्यन्ताभावः, अन्योन्याभावश्च तादात्म्य सम्बन्धाभावः, अन्योन्याभावः नाम भेदः इति। तत्र समस्त प्रसज्य प्रतिषेधस्य उदाहरणं भवति असूर्यं पश्या राजदाराः इति। अत्र राजदाराणां यः सूर्यदर्शन क्रियायाः अभावः सः अत्यन्ताभावः, यतः अत्र तादात्म्येतर संबंधस्य नाम समवाय संबंधस्य अभावः वर्तते। कुतः तथा इत्युक्ते दर्शनकर्तरी नाम दर्शनक्रिया समवाय, दर्शनकर्तरी दर्शनक्रिया समवायेन तिष्ठति, क्रियावतोः समवायः इत्युक्तत्वात् इति सिद्धान्तात्। एवञ्च दर्शनकर्तरी दर्शनक्रिया समवायेन तिष्ठति, तस्याः अभावः समवाय संबंध अभावः एव। अत्र सूर्यकर्मक दर्शन प्रतियोगिताक अभाववन्तः राजदाराः इति बोधः तेन जायते। एवं गेहे घटो नास्ति, घटो न पटः इति असमस्तस्य प्रसज्य प्रतिषेधस्य उदाहरणम्। आद्ये नाम गेहे घटो नास्ति इत्यत्र घटकर्तृकसत्तायाः अभावः तादात्म्य संबंध भिन्न संबंधाभावः एव, अतः अत्यन्ताभावः अत्र। गेह निरूपित विषयतावत् घटकर्तृकसत्ता प्रतियोगिता का अभाव इति तत्र बोधः जायते। अन्ते नाम घटो न पट इत्यत्र यो घटत्वाभावः नाम पटे यो घटत्वाभावः स तादात्म्य संबंधाभावः एव, अतः अयम् अन्योन्याभावः। अत्र आरोपित पटत्ववान् घटः इति घटत्वावच्छिन्न प्रतियोगिताक भेद विशिष्टः घटः इति बोधः जायते। एवं समस्तस्य असमस्तस्य च प्रसज्य प्रतिषेधस्य कः अर्थः? तत्र एकत्र अत्यन्ताभावः अर्थः, अपरत्र अत्यन्ताभावः अन्योन्याभावश्च अर्थः इति प्रकटितम्। अत्र मध्ये कश्चन प्रश्नो भवति, इह घटो भविष्यति इत्यत्र भविष्यतः घटस्य स्वाधिकरणे कपालादौ यो अभावः सः प्रागभावः, एवमेव भूतस्य घटस्य घटो नष्टः इत्यादि स्थले प्रध्वंसाभावः इत्युच्यते। अनयोरपि अभावत्वात् नैद्योत्यत्वं स्यात् इति आक्षेपः, प्रश्नाशयः इति। एवञ्च प्रागभाव प्रध्वंसाभावयोरपि नैद्योत्तत्वं स्यादिति यः आक्षेपः कृतः, तत्र ग्रन्थकारः कथयति प्रागभाव प्रध्वंसाभावौ तु न नयद्योत्यो, नाम नया नैव द्योत्यते। अनयोः न्यैद्योत्यत्वं तु शब्दशक्ति स्वभावात् प्रतीयते। यदि नाम अत्रापि न्यैद्योत्यत्वम् अस्ति इति आक्षिपन्ति चेत् सा प्रतीतिस्तु शब्दशक्ति स्वभावादेव वर्तते, न तु वास्तविकी। अधुना नयर्थः विशेष्यः भवति क्रियागुणौ प्रति इति निरूपणं क्रियते। तत्र नै द्योत्ययोः द्वयोः मध्ये नाम अत्यन्ताभाव अन्योन्यभाव इत्यनयोः मध्ये अत्यन्ताभावो विशेष्यतया तिङ्गर्थक्रियान्वयी भवति। नयर्थः अत्यन्ताभाव विशेष्यकबोधे तिङ्पद तिङ्समभिव्याहृत धातुजन्योपस्थितेः कारणत्वात्। अत्र कश्चन कार्यकारणभावः स्वीकृतः, नाम अत्यन्ताभाव विशेष्यकबोधं प्रति तिङ्समभिव्याहृत धातुजन्योपस्थितिः कारणम्
तस्मादेव नय नाम नय इत्युक्ते अत्यन्ताभावः विशेषतया तिङ्गर्थक्रियान्वयी भवति इति। तथा च घटो नास्ति इत्यत्र घटकर्तृकसत्ता प्रतियोगिताकः अभावः इति बोधः। अतएव अहं नास्मि त्वं नासि इत्यादौ घटौ नस्तः घटाः न सन्ति इत्यादौ च पुरुषवचन व्यवस्था च उपपद्यते। अन्यथा युष्मदादेः तिङ्सामानाधिकरण्याभावात् मदभावो अस्ति इत्यादाविव सा च न स्यात्, नाम पुरुष व्यवस्था वचन व्यवस्था च न स्यात्। अत्र अयं भावः। अत्यन्ताभाव स्थले नयर्थः यः अत्यन्ताभावः तस्य विशेष्यतया भानात् सः विशेष्यः भवति। अत्यन्ताभावः विशेष्यः यस्मिन् बोधे तादृशे नाम अत्यन्ताभाव विशेष्यक बोधे तिङ्पद नाम तिङ्समभि व्याहृत पदजन्योपस्थितिः कारणम् इति कार्यकारणभावः उक्तः। अत्र तिङ्पदं कृदन्तस्यापि उपलक्षणम् इति स्वीकर्तव्यम्। तथा च नयर्थ अत्यन्ताभावनिष्ठ विशेष्यता निरूपित प्रकारता संबंधेन शाब्दबोधं प्रति क्रियात्व गुणत्व एतदन्यतरवाचक पदजन्या उपस्थितिः कारणम् इति कार्यकारणभावः फलति। घटो नास्ति इत्यादौ घटकर्तृकसत्ता प्रतियोगिताकः अभावः इति उदाहरणम् इत्यत्र समन्वयं पश्यामः उक्तकार्यकारणभावस्य। घटो नास्ति इत्यत्र नयर्थः भवति अत्यन्ताभावः, स च विशेष्यः भवति। तस्मात् विशेष्यता अभावनिष्ठा, सत्ता प्रकारः भवति प्रकारता च सत्तायां। तत्रैव च सत्तायाम् असधातुजन्योपस्थितिरपि वर्तते। एवञ्च अत्यन्ताभावनिष्ठाया विशेष्यता तन्निरूपिताया प्रकारता नाम असधातुपस्थाप्य सत्तायां या प्रकारता तेन प्रकारताख्य संबंधेन शाब्दबोधनिष्ठाया कार्यता तत्कार्यत्वावच्छिन्न कार्यं प्रति क्रियात्व गुणत्व अन्यतरवाचकं यत् पदं प्रकृते अस्ति इति क्रियापदं तत्पदजन्याया उपस्थिति सत्तारूप व्यापारार्थिकाया उपस्थितिः तस्याः कारणत्वम् इति। तिङ्गर्थक्रियोपस्थाप्य सत्तायां प्रकारता वर्तते, सा च अत्यन्ताभावनिष्ठ विशेष्यता निरूपिता। अत्र सत्तारूप व्यापारस्य कर्ता घटः भवति इत्यतः घटकर्तृकाया सत्ता, सा च सत्ता अभावस्य प्रतियोगिनी। यतोहि अभावस्य नाम यस्य अभावः सः प्रतियोगी भवति इति कृत्वा सत्तायाः अभावः खलु उच्यते अत्र। तस्मात् सत्ता अभावस्य प्रतियोगिनी इति कृत्वा घटकर्तृकसत्ता प्रतियोगिताकः नाम घटकर्तृकसत्ता प्रतियोगिता निरूपकः अभावः इति बोधः अत्र जायते। अतएव नाम नयर्थ अत्यन्ताभावस्य क्रियागुणो प्रति विशेष्यत्व स्वीकारादेव अहं नास्मि त्वं नासि इत्यादौ घटो नस्तः घटाः न सन्ति इत्यादौ च पुरुषवचन व्यवस्था च संगता भवति। अभावो अत्र प्राधान्येन वर्तते यस्य सत्ता विशेषणं। सत्ता हि अभावस्य प्रतियोगिनी इति पूर्वमेव उक्तम्। अहं त्वं घटौ घटाः इत्येते कर्तृत्वेन वर्तन्ते। तत्र प्रयोगे सत्ता अभावयोः सामानाधिकरण्यात् तदनुसारेण पुरुषवचन व्यवस्था उपपद्यते। एतद्विपरीतं यदि नयर्थस्य विशेषणत्वं क्रियायाश्च विशेष्यत्वं तदा मदभावो अस्ति इत्यादिवत् मत्प्रतियोगिताक अभावकर्तृक सत्तार्थ प्रतीत्या अभावस्य कर्तृत्वेन तेन सह सत्ता क्रियायाः सामानाधिकरण्यात् अभावमनुसृत्य अन्यपुरुष एकवचन प्रयोगः क्रियते। तथा अहं नास्मि इत्यत्रापि मत्कर्तृकसत्ता प्रतियोगिताकः अभावः इत्येतस्य स्थाने अस्मत्प्रतियोगिताकभाव कर्तृकसत्ता इति बोधात् अभावस्य सत्तायाः विशेषणत्वेन क्रियायाः अभावेन सह सामानाधिकरण्यात् अस्मि इत्येतस्य स्थाने अस्ति इति प्रयोगापत्तिः इति एकः दोषः। एवमेव घटौ नस्तः घटाः न सन्ति इत्यत्रापि घटकर्तृकसत्ता प्रतियोगिताकः अभावः इत्यपेक्षया घटप्रतियोगिताक अभावकर्तृकसत्ता इति बोधे द्विवचन बहुवचनापेक्षया अभावस्य कर्तृत्वात् एकवचनं च स्यात् इत्यपि दोषः अत्र ज्ञातव्यः। तस्मात् नयर्थः विशेष्यतया तिङन्तार्थ क्रियान्वयी इत्येव स्वीकार्यम्। एवञ्च नयर्थः विशेष्य एव भवति, तिङन्तक्रिया तत्र विशेषणम् इति। अत्र कश्चन प्रश्नः, असन्देहः इत्यादौ समासे अभाव विशेष्यक प्रतीतौ
उत्तर पदार्थ प्राधान्यम इति प्रतिपादक भाष्य ग्रंथस्य असंगतिः। तत्र उत्तर पदार्थ प्राधान्यम नये तत्पुरुषे इति पूर्वमुक्तं तद्विषये अत्र प्रश्नः क्रियते। असंदेह इत्यत्र अभाव विशेषक प्रतीतिः जायते, तस्मात् कथमत्र निर्वाहः क्रियते भवद्भिः इति चेत् अत्र उत्तरम् असंदेहः इत्यादौ तु आरोपितार्थक नयैव समासः। आरोपितार्थक नयैव समासः नाम पर्युदासः एव अत्र ग्राह्यः। आरोपितार्थक नया इत्युक्ते पर्युदासेन समासः भवति, नाम पर्युदास नया समासः, न तु प्रसज्य प्रतिषेधः अत्र स्वीकर्तव्यः। तर्हि अत्यन्ताभावस्य प्रतीतिः कथम् इति चेत् तत्तु फलितार्थतयैव इति ज्ञातव्यम्। तत्र फलितांशतया तत्र असंदेहः इत्यादौ अभाव विशेषक प्रतीतिः भवति, वस्तुतस्तु अत्र पर्युदासः एव। एवमेव वायौ रूपं नास्ति इत्यत्र तात्पर्यानुपपत्त्या रूप प्रतियोगिता का अत्यंताभावे लक्षणा। तेन वाय्वधिकरणिका रूपाभाव कर्तृका सत्ता इति बोधः। वस्तुतस्तु समनीयताभाव ऐक्यमाश्रित्य, समनीयताभाव ऐक्यमित्युक्ते समनीयतौ समानाशयौ यौ अभावौ रूपकर्तृक सत्ताभावः रूपाभावश्च तौ तयोः ऐक्यमाश्रित्य रूपाभावः इति फलितार्थः। अरूपम् अस्ति इत्यर्थकं वा तत् इति वक्तव्यम्। अरूपमिति समस्तं पदं पर्युदास प्रतिषेधात्मकम्। यत्र वायौ रूपमारोप्यते नया तद्राहित्यञ्च, नाम नया तद्राहित्ये तेन आरोपित रूपत्ववत् वाय्वधिकरणक स्पर्शादि कर्तृक सत्ता इति बोधः जायते। आरोपित रूपवान् यो वायुः तदधिकरण स्पर्शादि कर्तृक सत्ता इति बोधः यतः रूपाभाव प्रतीतिरिति। उक्तमेव पूर्वं यद् अत्यन्ताभावेपि प्रसक्तं हि प्रतिषिध्यते इति न्यायेन आरोपित प्रसंगस्यैव निषेधः। तेन वायौ रूपं नास्ति इत्यादावपि वायौ रूपारोपं कृत्वैव निषेधः नया बोध्यते, न तु साक्षात् तदभावः। अनेन अत्यंताभाव प्रकारक क्रिया विशेषकः बोधः इति तार्किकोक्तमपि निरस्तम्। ते हि वायौ रूपं नास्ति इत्यादि स्थलेषु अत्यंताभावः प्रकारः क्रिया च विशेष्यम् इति यत्र तादृशबोधः अत्यंताभाव स्थले जायते इति वदन्ति। नेक्स्ट, परन्तु पूर्वोक्त व्याख्यानेन इदं स्पष्टं यत् प्रसज्य प्रतिषेधे अत्यंताभाव एव विशेष्यः भवति, क्रिया तु विशेषणम्। अधुना तार्किकाः प्रसज्य प्रतिषेधे नाम नयर्थ विषये किं वदन्ति इति तेषां मतम् अनूद्य खण्ड्यते। तत्र विशिष्य नयर्थ बोधः कथं जायते तेषां तद्विषये अत्र खण्डनं प्रवर्तते। अत्र तार्किकः किम् उपस्थापयति? सः वदति एतावता भवता कृतेन निरूपणेन घटो नास्ति इत्यादौ घटकर्तृकसत्तादि प्रतियोगिताकः अभावः इति बोधः अङ्गीक्रियते। तथा च तिङर्थ प्रकारक नयर्थ अत्यंताभाव विशेष्यक बोधस्य अत्र स्वीकारे अभावज्ञानं प्रति प्रतियोगी ज्ञानस्य कारणत्वात् पूर्वं प्रतियोगिनः घटकर्तृकसत्तारूप पदार्थस्य उपस्थितिर्भवति। तेन घटरूपो अर्थः प्रथमं बुद्धः नाम ज्ञातः पश्चान्नया निवर्तयितुं न शक्यते, विद्यमानस्य नयि सहस्रेणापि निवर्तयितुम् अशक्यत्वात्। नाम अधुना अत्र घटः वर्तते, तर्हि तद्दृष्ट्वा अत्र घटः नास्ति इति कथञ्चिदपि यथा निराकर्तुं न शक्यते, तस्मात् विद्यमानस्य नयि सहस्रेणापि निवर्तयितुम् अशक्यत्वात्। अविद्यमानस्य च यदि अत्र घटः नास्ति तर्हि कथमपि तस्य यदि निषेधोपि क्रियते नाम नास्ति चेत् तत्र किं फलम्? अतः नेक्स्ट, अविद्यमानस्य च पदार्थस्य स्वतः एव असिद्धत्वात् तस्य निषेधस्य वैयर्थ्याच्च। तदुक्तं श्रीहर्षेण खण्डनखण्ड खाद्यग्रन्थे सताञ्चन निषेधोऽस्ति सोऽसत्सु च न विद्यते जगत्येन न्यायेन जगत्यनेन न्यायेन नयर्थः प्रलयं गतः। सतांचन निषेधोऽस्ति नाम ये पदार्थाः वर्तन्ते सत्पदार्थाः तेषां निषेधः वक्तुं न शक्यते। सः असत्सु च न विद्यते, स च अभावः असत्सु इत्युक्ते पूर्वमेव
अभावः वर्तते चेत् पुनः तत्र किं वक्तव्यम्? अनया रीत्या जगत्यनेन जगति अनेन न्यायेन नयर्थः प्रलयं गतः, तस्मात् नयर्थः क्वापि नास्ति इति। एवञ्च सत्पदार्थानां निषेधः नास्ति, असत्पदार्थानां च निषेधो नास्ति। नासतो विद्यते भावः नाभावो विद्यते सतः इति न्यायेन नयर्थः यत्किञ्चिन्नास्ति जगति इति तस्य आशयः। अत्र ग्रन्थकारः कथयति खण्डनकारोक्तरीत्या नयर्थः नास्ति एव इति वक्तुं न शक्यते। कुतः इत्युक्ते अस्माकं मते बोद्धपदार्थः वर्तते एव। यतः बौद्धो हि शब्दः वाचकः, बौद्ध एव अर्थः वाच्यः इति उक्तत्वात् बुद्धिसतः अपि अर्थस्य नया बाह्यसत्ता निषेधः भवत्येव। बुद्धौ सन्नपि घटः बहिः नास्ति इत्यर्थात्। यतः यस्य घटस्य निषेधः क्रियते सः बुद्धिस्थस्तु वर्तते एव, स बुद्धौ वर्तमानोपि बहिः नास्ति इत्यर्थः वक्तव्यः। नेक्स्ट, अतएव शशशृङ्गादीनां निषेधः प्रातिपदिकत्वं च सिद्धम्। एतत् सर्वं शक्तिप्रकरणे बौद्धार्थनिरूपणप्रसङ्गे अस्माभिः विस्तरेण प्रतिपादितम्। अधुना अत्र आक्षेपः क्रियते नैयायिकेन, बौद्धार्थस्वीकारः अस्माभिः क्रियते खलु, तत्र बौद्धार्थस्वीकारेण नया बाह्यसत्ताशून्यस्यापि निषेधः सम्भवति इति क्लिष्टकल्पनापेक्षया घटपद अस्तिपदाभ्यां या घटविषया बुद्धिः जायते, नाम घटः अस्ति इत्यत्र या घटविषया बुद्धिः जायते सा नया निवर्त्यते इति उच्यतां। बौद्धार्थस्वीकारः किमर्थः इत्युक्ते अत्र समाधानम् अस्माकम् एतदाक्षेपं प्रति, आक्षेपकर्तारं प्रति च, बुद्धिर्हि न शब्दवाच्या, केनापि शब्देन बुद्धेः वाच्यत्वं न संभवति, अतः नया तस्याः निषेधः एव कर्तुं न शक्यते। शब्दवाच्यस्यैव नया निषेधसम्भवात्। नयः असत्वे येन शब्देन यस्य अस्तित्वं प्रतिपाद्यते तस्यैव अभावः नया बोध्यते। अर्थात् घटः अस्ति इत्यत्र नयः इत्यत्र नयि नास्ति, अतः घटस्य अस्तित्वं प्रतीयते। घटः अस्ति इत्यत्र नयि न प्रयुक्तः अस्माभिः, तस्मात् घटस्य अस्तित्वं तत्र प्रतीयते। यदा तु वाक्ये घटो नास्ति इति नयि प्रयुज्यते तदा घटस्य अभावः प्रतीयते, नाम घटस्य अस्तित्वं निषिध्यते नया इत्यर्थः तत्र। एवञ्च अनेन स्पष्टं यत् बुद्धेः शब्दवाच्यत्वाभावात् नया तस्याः निषेधस्य असंभवात् नैयायिकैः शशशृङ्गो नास्ति इत्यत्र शृङ्गे शशीयत्वभ्रमः इति क्लिष्टकल्पना कृता, सा अनपेक्षिता। यतः तस्य बोद्धार्थत्वस्वीकारादेव सरलतया उपपत्या भ्रमत्वादिकल्पना अन्याय्या। बुद्धिप्रदेशे तु सर्वस्यापि पदार्थस्य सत्ता भवत्येव, बाह्यजगति तस्य अस्तित्वद्योतनाय अस्ति इति प्रयुज्यते, अभावद्योतनाय च नास्ति इति प्रयुज्यते इति। इत्येतावता बौद्धपदार्थः वर्तते इति निरूपितं। नैयायिकस्य यः आक्षेपः आसीत् बौद्धपदार्थः नाङ्गीकार्यः इति तन्निरस्तम् अनेन व्याख्यानेन। अधुना घटो न पटः इत्यत्र तार्किकमतखण्डनं क्रियते। नाम घटो न पटः इत्यत्र यथा तार्किकाः बोधं कुर्वन्ति, नाम शाब्दबोधं प्रकटयन्ति प्रदर्शयन्ति, तस्य खण्डनं सम्प्रति क्रियमाणं वर्तते। अत्र आक्षेपः एवं वर्तते, घटो न पटः इत्यत्र नयः भेदवाचकत्वे भेदे घटस्य प्रतियोगिता संबंधेन अन्वय उपपादनार्थं नामार्थयोः अभेदातिरिक्तः संबंधः अव्युत्पन्नः इति व्युत्पत्तौ निपातातिरिक्त विशेषणदाने गौरवं खलु इति तेषाम् आक्षेपः अस्माकं कृते। अस्मान् प्रति ते एवम् आक्षिपन्ति इति चेत् अत्र अस्माकं समाधानम् एवं वर्तते, घटो न पटः इत्यत्र घटपदस्य घटप्रतियोगिक भेदाश्रये अप्रसिद्धा शक्तिरेव लक्षणा नैपदन्तु तात्पर्यग्राहकम्। तात्पर्यग्राहकत्वं च द्योतकत्वमेव इति पूर्वमेव निरूपितम्। अतएव अन्योन्याभावबोधे प्रतियोग्यनुयोगी पदयोः समानविभक्तिकत्वं नियामकम् इति वृद्धोक्तं संगच्छते। तत्र शिष्टाः कथयन्ति अन्योन्याभावबोधे प्रतियोगी अनुयोगी पदयोः समानविभक्तिः भवति। अयं भावः अत्र घटो न पट इत्यत्र घटप्रतियोगिताकभेदाश्रयः पटः अथवा भेदवान् पटः इति यः बोधः जायते,
नयः भेदवाचकतया घटस्य प्रतियोगितया भेदे अन्वयः भेदस्य च आश्रयतया पटे अन्वयः तेन घटपदस्य तिङ्सामानाधिकरण्याभावात् प्रथमा न स्यात्। अत्र घटपदस्य प्रतियोगितया भेदे अन्वयात् तिङा तस्य सामानाधिकरण्यं नास्ति, अतः तत्र प्रथमायाः अनापत्तिः। अतएव अस्माभिः घटप्रतियोगिकभेदाश्रये लक्षणा उच्यते। लक्षणा नाम अप्रसिद्धा शक्तिः। न तु साक्षात् भेदः नया उच्यते, नया तु घटस्य यः भेदः पटे तस्य द्योतनं क्रियते, भेदाश्रये पटे लक्षणया भेदः लक्ष्यते इत्यर्थः। अतः नयः द्योतकत्वस्वीकारे नास्ति व्युत्पत्तौ निपातातिरिक्त विशेषणस्य अपेक्षा इति। अत्र तार्किकाः किञ्चित् विपरीततया वर्णयन्ति। ते एवं कथयन्ति, घटपदं घटप्रतियोगिके लाक्षणिकं, नैपदं तु तद्भेदवती, भेदवत् इत्यस्य भेदाश्रयः इत्यर्थः। अतः घटप्रतियोगिक भेदवान् पटः, भेदवान् पटः इत्युक्ते भेदाश्रयः पटः इति बोधः इति आहुः कथयन्ति नैयायिकाः। अयमभिप्रायः घटपदं घटप्रतियोगिके लाक्षणिकं तस्य घटप्रतियोगिकस्य नाम घटस्य प्रतियोगिता संबंधेन भेदवती लाक्षणिके नयर्थ एकदेशे भेदे अन्वयः तेन उक्तबोधः जायते। अत्र ग्रन्थकारः कथयति, एवं रीत्या लक्षणा स्वीकर्तुं न शक्यते पदद्वये। तत्र पदद्वये लक्षणा इत्येव गौरवं न, एकदेशे यः अन्वयः क्रियते तत्रापि व्युत्पत्तिविरोधः इति। कथमित्युक्ते भेदवती नयर्थे भेदस्य एकदेशत्वात् तत्र घटार्थ अनन्वयापत्तिः, पदार्थः पदार्थेन अन्वेति न तु तदेकदेशेन इति न्यायात्। यदि तत्र भेदवती नयर्थे एकदेशे भेदे अन्वयः क्रियते घटपदार्थस्य, तर्हि एकदेशे अन्वयात् व्युत्पत्तिविरोधः। पदद्वये लक्षणा च गौरवाय भवति। अपि च भाष्यमते, अस्माकं वैयाकरणानां मते भाष्यस्यैव परम प्रामाण्यमिति कृत्वा भाष्यमते लक्षणायाः निपातानां वाचकत्वस्य च अस्वीकारात् एतदुपेक्षम्। एवञ्च निपातानां वाचकत्वस्वीकारे लक्षणाङ्गीकारे च भाष्यविरोधः भवति। तस्मात् तार्किकोक्तम् इदं न समीचीनं, न स्वीक्रियते अस्माभिः इति कृत्वा अयं पाठः अत्र पूर्णः जातः। अधुना सर्वस्यापि विषयस्य नाम ये विषयाः अत्र प्रतिपादिताः तेषां सिंहावलोकनन्यायेन पुनरेकवारं संक्षेपेण विषयदार्ढ्याय स्मरणं भवतु इति कृत्वा सर्वस्यापि सारः उच्यते। जागरूकतया शृण्वन्तु। तत्र अस्माभिः आदौ नयः द्वितीयप्रकारस्य प्रसज्यप्रतिषेधविषये पठितं। प्रसज्यप्रतिषेधो हि समस्तः असमस्तश्च इति द्विविधः, तस्यापि द्वैविध्यं प्रतिपादितं। तत्र विशेष्यतया क्रियायाम् अन्वयात् सुबन्तेन असामर्थ्ये सत्यपि असूर्यललाटयोः दृशितपोः इत्यादि ज्ञापकात् समासः भवति। प्रसज्यप्रतिषेधो हि क्रियया सह यत्र नै इत्यादि वृद्धोक्तकारिकया प्रसज्यप्रतिषेधस्य लक्षणमपि उक्तम्। अत्र क्रियापदं गुणस्यापि उपलक्षणम् इति नयसूत्रभाष्योक्तप्रमाणं प्रदर्शितम्। तत्र समस्तस्य अत्यन्ताभावः अर्थः असूर्यं पश्या राजदाराः इत्युदाहरणम्। असमस्तनयः तु नाम असमस्तस्य प्रसज्यप्रतिषेधस्य तु अत्यन्ताभावः अन्योन्याभावश्च इति अर्थद्वयं। गेहे घटो नास्ति इति अत्यन्ताभावस्य उदाहरणम्, अन्योन्याभावस्य उदाहरणं घटो न पटः इति। अत्यन्ताभावः तिङर्थ क्रियायां विशेषतया अन्वेति, असन्देहः इत्यादौ तु आरोपित नयर्थक नयैव समासः। अत्यन्ताभावस्तु तत्र फलितः एव, तस्मात् असन्देहः इत्यादि स्थलेषु पर्युदास एव ग्राह्यः। ततः नयर्थबोध विषये तार्किकाणां विप्रतिपत्तिरासीत् यत् सतः निषेधः सहस्र नयापि कर्तुं न शक्यते, असतश्च असिद्धत्वात् निषेध एव व्यर्थः इत्यतः नयर्थः नास्ति एव इति खण्डनकारपक्षे स्थित्वा तेन आक्षेपः कृतः। बोद्धार्थस्वीकारापेक्षया अभावज्ञानं प्रति प्रतियोगिज्ञानस्य कारणतया पूर्वं घटसत्तारूपो अर्थः भासेत, तस्य नया निषेधः उच्यतां यतः बोद्धः पदार्थ एव नास्ति इति तेषां मतं। तस्याः विप्रतिपत्तेः निराकरणं च ग्रन्थकारेण कृतं। बुद्धिप्रदेशे सर्वस्यापि पदार्थस्य सत्वात्
बौद्धः अंगीकर्तव्य एव। तस्य बाह्यजगति अस्ति इत्यनेन अस्तित्वं प्रतिपाद्यते, नास्ति इत्यनेन तदभावश्च। घट अस्ति पदाभ्यां या घटसत्ता बुद्धिर्जाता सा नया निवर्त्यताम् इति चेत् न बुद्धेः शब्दवाच्यत्वाभावात् तस्याः निषेधस्य असंभवात् इति। ततः घटो न पटः इत्यत्र शाब्दबोधवर्णने अपि तार्किकाणां महान् मतभेदः वर्तते, दोषश्च तत्र वर्तते। तत्र तार्किकमते दोषसत्वात् तत्याज्यमिति निरूपितं। तार्किकाः घटपदस्य घटप्रतियोगिके लक्षणा नयस्तु तद्भेदवती इति, घटपदस्य च नयर्थ एकदेशे भेदे अन्वयः, तेन घटप्रतियोगिक भेदाश्रयः पटः इति बोधः जायते इति वदन्ति। तत्र पदार्थेकदेशे अन्वयः नाम क्रियते भेदवति नयर्थे भेदे अन्वयात्, घटस्य अन्वयात् पदार्थः पदार्थेन अन्वेति इति न्यायविरोधः भवति। पदद्वये लक्षणा च गौरवाय भवति। एते बहवः दोषाः एतादृश अर्थकरणे वर्तन्ते इति कृत्वा, किञ्च निपातानां वाचकत्वमपि अनेन आयाति, तत्तु भाष्यविरुद्धम् इति, तस्मात् एतत् सर्वं भाष्यविरुद्धमस्ति इति कृत्वा अस्माभिः निराक्रियते इति रीत्या उपसंहृत्य अयं पाठः समाप्तः। अग्रिमपाठे निपातविशेषस्य एव इत्यस्य विषये पठिष्यामः। समाप्तोऽयं पाठः। शुभमस्तु।